Namaste devotees. Lord Parashurama is one of the avatar of Lord Sri Vishnu. Let's listen to a very powerful Lord Parashurama mantra in this video. The devotee who will listen to this mantra with devotion for complete 108 times will get freedom from all worldly fears. Wishes will be fulfilled and negativity will be destroyed. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Shri Parashuramaya Namaha. येनाशेषहताहिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारीकृता। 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 येनाशेषहताहिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहताहिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः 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 भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहताहिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः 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 भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता। येनाशेषहता हिताङ्गरुधिरैः सन्तर्पिताः पूर्वजाः। भक्त्या चाश्वमुखे समुद्रवसना भूर्हन्तकारी कृता।